अधर्व रहस्य उत्तराखण्डे श्री लक्ष्मीनारायण हरे। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेन् लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरिकमतं तत्र चानन्तभोगि तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कविताभूतमेरुं तत्रत्यं शान्तमूर्तिं मणिमयमपितं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणादिभिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः अग्निर्नारायणः साक्षान् नारायण नमोऽस्तुते। नारायण उपास्यस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः सिद्धिर्नारायण नमोऽस्तुते। निरमावेदितानन्तकल्याणगुणवारिधे नारायण नमस्ते नरकार्णवतारक। जन्ममृत्युजराव्याधिपारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञानसाध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु वामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। पालिकाशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकशालिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वां विना न हि मे गतिः। धर्मार्थकाममोक्षाख्यपुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनश्चेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये विदुष्टितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नामोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम्। तदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यत्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता कामयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृक् तदन्यः कोत्र पापेभ्यः त्रादास्ति जगदीशले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थनारहतं चैव मूलाष्टकमतः परं यः पठेत् पुण्यां नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। ॐ नमो नारायणाय। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी सृज्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परम् लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीमिति जपेत्। तद्वद्होमादिकं कुर्यात् एतत् सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम्। सर्वान् कामानवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सिद्धिः। तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सिद्धिः। यत्रैतत् पुस्तकं पृच्छेत् लक्ष्मीनारायणात्मकम्। भूतपैशाचवेतालभयं नैव तु सर्वदा। द्विवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम्। सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सिद्धिः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। यदर्वरहस्ये उत्तरभागे नारायणहृदयम्। अथ श्रीलक्ष्मीहृदयम्। हस्तद्वयेन कमले धारयन्ती स्वलीलया हारनूपुरसंयुक्तां महालक्ष्मीं चिन्तयेत्। कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्तां विद्युत्सकार्कसदृशां परमाङ्कसंस्थां ध्यायेत् विभीषणतपारयुगां जनित्रीम्। पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वयान्वितां लक्ष्मीं ध्यायेति मन्त्रेण स भवेत् पृथिवीपतिः। मातुलुङ्गगदाकेते पाणौ पात्रं च बिभ्रति वागलिङ्गं च मानं च बिभ्रति हितमूर्धनि। वन्दे लक्ष्मीं परशिवमणिं सिद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानाम् आद्यां शक्तिं सकलजननीं सर्वमाङ्गल्ययुक्तां श्रीमत्सौभाग्यजननीं सौम्यलक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः। तदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीं। समस्तसम्पत्सुखदां महाश्रियं समस्तकल्याणकरीं महाश्रियं समस्तसौभाग्यकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं। विज्ञानसम्पत्सुखदां महाश्रियं विचित्रवाग्भूषिकरीं मनोरमाम् अनन्तसौभाग्यसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियां। समस्तभूतान्तरसंस्थिता त्वं समस्तभक्तेश्वरी स्वरूपे कन्याप्रियत्वत्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः। दारिद्र्यदुःखौहतमोनिहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व। दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिचिन्त्य मां श्रीः। विष्णुस्तुतिपरां लक्ष्मीं स्वर्णवर्णस्तुतिप्रियां वरदाभयदां देवीं वन्दे त्वां कमलेक्षणे। अम्ब प्रसीद करुणा परिपूर्णदृष्ट्या मां त्वत्कृपा द्रविणगेहमिमं कुरुष्व। आलोकय प्रणतहृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्रीः। शान्त्यै नमोऽस्तु शरणागतरक्षणायै शान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै शान्त्यै नमोऽस्तु दुरितक्षयकारणायै भाग्यै नमोऽस्तु धनधान्यसमृद्धिदायै सत्यै नमोऽस्तु सतिशेखरसंस्थितायै सत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरकारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसिद्धसुपूजितायै दित्यै नमोऽस्तु मम दुर्गतिभञ्जनायै रत्यै नमोऽस्तु वरसद्गतिदायकायै देव्यै नमोऽस्तु दिविदेवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशकायै शान्त्यै नमोऽस्तु धरणीधरवल्लभायै नित्यै नमोऽस्तु पुरुषोत्तमवत्सलायै तीव्रदारिद्र्यतमोपहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै। जयतु जयतु लक्ष्मी लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मपद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करा श्रीः। जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु सिद्धा सिद्धजाम्बूनगाभा जयतु जयतु कान्ता काशीमद्भासिताङ्गी जयतु जयतु शान्ता सिद्धमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च चक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमानिशस्ते। विलोकमिति ये विधिर्मम नितिं विसृज्यान्तरं त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये कदञ्चितफलस्थितं कमलवासिनि श्रीविमान् समर्पय समुद्रिकां सकलभाग्यसंसूचिकां। कलयापेथा देवी जीवन्ति सचराचराः तथा सम्पत्करी लक्ष्मी सर्वदा सम्प्रसीदमे। यथा विष्णुध्रुवं नित्यं स्वकलां सन्निवेशयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पय। तत्त्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम्। उदास्तान्मत्फाले परमपदलक्ष्मीस्फुटकला सदा वैकुण्ठश्री निवसतु कलां नयनयोः। वसेत्सत्ये लोके मम वसति लक्ष्मीर्वरकला प्रियस्येतद्वीपे निवसति कलां स्वकरयोः। तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकलावसीत् सूर्याचन्द्रमसौ यावत् तावल्लक्ष्मीपतिश्रियौ। सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीमहालक्ष्मी त्वत्कलामयि तिष्ठतु। अज्ञानतिमिरं हन्तुं सिद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदां त्वत्कलामयि संस्थिता। हरतु क्षिप्रं तमः सूर्यप्रभायता वितनोतु मम श्रेयः त्वत्कलामयि संस्थिता। ऐश्वर्यमङ्गलोत्पत्तिः त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव। भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु। पुनासि मां त्वत्कलयैव यस्मात् अतः समागच्छ ममाग्रतस्त्वम्। परं पदं श्रीभवति प्रसन्ना मय्युत्थितेन प्रविशादिलक्ष्मीः। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोकस्थिते लक्ष्मी त्वं ममागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। एतद्दीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिता देवी जगन्मातः प्रसीद मे। क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधये त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्नकमले देवी प्रसन्नहृदया भव। श्रीधरे श्रीमहालक्ष्मी त्वदन्तस्थं महानिधि शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोग्ध्री कृपामयी त्वत्कुक्षिगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्त फलदे शिवे त्वद्गर्भगत हेमादीं सम्प्रदर्शय दर्शय। रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमं रूपं मातर्मे सम्प्रदर्शय। आविर्भव मनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्स भैः युक्त्वा कामं गौरिव रक्ष माम्। देवी शीघ्रं ममागच्छ धरणी गर्भसंस्थिते मातस्त्वद्भृत्य भृत्योऽहं मृगये त्वां कुतूहला। उत्तिष्ठ जागृहि मयि समुत्तिष्ठसि जागृहि अक्षय्यान्यनकलशां सुवर्णेन सुपूरितान् निक्षेपान्नि समाकृत्य समुद्धृत्य ममाग्रतः समुन्नतानना भूत्वा सम्यग् देहि धरातलात्। मत्सन्निधिं समागच्छ मदाहितकृपारसा प्रसीद श्रेयसां दोग्ध्री लक्ष्मीः नयनाग्रतः। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सम्प्रीत्या प्रसन्ना वरदा भव। आनीतां त्वया देवी निधीं सम्प्रदर्शय अद्यक्षणेन सहसा दत्त्वा संरक्ष मां तदा। मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु अभयं कुरु मे देवी महालक्ष्मी नमोऽस्तु। समागच्छ महालक्ष्मी सिद्धजाम्बूनदस्थिते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। लक्ष्मी भुवङ्गता भासि यत्र यत्र हिरण्मयी। तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय। क्रीडन्ति बहुधा भूमौ परिपूर्णकृपामयि मम मूर्धनि ते हस्तम् अविलम्बितमर्पय। फलभाग्योदये लक्ष्मी समस्तपुरवासिनी प्रसीद मे महालक्ष्मी परिपूर्णमनोरथी। अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैरुक्तैः समागत्य मुदान्विते। समागत्य समागत्य ममाग्रे भवसि स्थिरा करुणारसनिस्यन्दनेत्रद्वयविलासिनी। सन्निधत्स्व महालक्ष्मी त्वत्पाणिं मम मस्तके करुणासुधया मां त्वम् अभिषिच्य स्थिरं कुरु। सर्वराजगृहे लक्ष्मी समागत्य बलान्विते स्थित्वा सुपुरतो मेऽद्य प्रसादेनाभयं कुरु। सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजस्थिते लक्ष्मी त्वत्कलामयि तिष्ठतु। आद्यादि महालक्ष्मी विष्णुवामांसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम्। प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सुप्रीता सुस्थिरा भव मद्गृहे। यावत् तिष्ठन्ति वेदाश्च यावच्चन्द्रदिवाकरौ यावत् विष्णुश्च यावत् त्वं तावत् कुरु कृपां मयि। सान्द्रीकला यथा शुक्ले वर्धते दिने दिने यथा दयामय्येव वर्धतामभिवर्धताम्। यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। योगिनां हृदये नित्यं यथा तिष्ठति विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते। नारायणस्त्वमपि नित्यविभू तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्रीः। विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः। दयासुवृत्तिं कुरुतां मयि श्रीः सुवर्णवृत्तिं कुरु मे करे श्रीः। नमां त्यजेताश्रितकल्पवल्ली सद्भक्तिचिन्तामणि कामधेनो। नमां त्यजेता भवसु सुप्रसन्ने गृहे कलत्रेषु च पुत्रवर्गे। आद्यादिमाये त्वमजाण्डबीजं त्वमेव साकार निराकृति त्वं। भयाधृताक्षाब्द भवाण्डसङ्गाः चित्रं चरित्रं तव देवि विष्णोः। ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम्। अम्बत्वत्ववाक्यानि सूक्तासूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम्। भवन्तं शरणं गत्वा कृतार्थासि पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे। अनन्ता नित्यसुखिनः त्वद्भक्तास्त्वत्परायणाः इति वेदप्रमाणाद्धिदेवि त्वां शरणं व्रजे। तव प्रतिज्ञामद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य सञ्चिन्त्य प्राणान् सन्धारयाम्यहम्। जलधीरस्त्वहं मातः त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामस्यां तावद्देहि दयानिधे। न मात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न हि जीवन्ति जलजा जलं त्यक्त्वा जलाश्रयाः। यथा हि पुत्रवात्सल्याज्जननी प्रसीतस्थने कष्टं चरितमागत्य सम्प्रीणयति वत्सला। यदि स्यात् तव पुत्रोऽहं माता त्वं यदि मामसि दयापयोधरस्तन्यसुधाभिरभिचिन्त्य माम्। वृद्ध्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृत्तिबिन्दूनां दोषाणां च न मे मतिः। पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽसि तव कोऽत्र जगत्त्रये। विधिनाहं न सृष्टश्चेत् न स्यात् तव दयालुता कामयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। कृपामदग्रजा किं ते अहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देहि दयानिधि। माता पिता त्वं गुरुतद्गति श्रीः त्वमेव सञ्जीवनहेतुभूता। अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देहि सत्यम्। आद्यादिलक्ष्मी भवसि प्रसन्ना विशुद्धविज्ञानसुखैकदोग्ध्री। अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भवसि प्रसन्ना। शेषवाग्याद्यमलापहन्त्री नवं नवं सुवाक्यदायिनी। ममैव विश्वाग्रसुरङ्गवर्तिनी भव प्रसन्ना वदने च मे श्रीः। समस्तसम्पत्तिविराजमाना समस्ततेजस्सु विभासमाना विष्णुप्रिये त्वं भव दीप्यमाना वाग्देवता मे वदने प्रसन्ना। सर्वप्रदर्शे सकलार्थदे त्वं प्रभास्तु लावण्यदया प्रदोग्ध्री। सुवर्णदे त्वं श्रीः भव श्रीः। हिरण्मयी मे नयने प्रसन्ना। सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखीतनश्रीः हिरण्मयी मे भवतु प्रसन्ना। समस्तविघ्नौघविनाशकारिणी समस्तभक्तोत्तरणे विचक्षणा अनन्तसम्मोदसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना। देवी प्रसन्नदयनीयतमाय मह्यं देवाधिनाथ भवदेव गणाधिबन्ध्ये मातश्चैव भव सन्निहितादृशो मे हत्या समं मम मुखे भवसि प्रसन्ना। मावत्सभैरभयदान करोति तस्ते मौलौ ममेति मयि दीनजनानुकम्पे मातः समर्पय मुदा करुणाकटाक्षं माङ्गल्यबीजमनस्विजन्ममातः। कटाक्षैः कामधुक्तव मनस्सि चिन्तामणिः करस्तुरकरुः नवनिधित्वमेवेन्दिरे भवेत्तव दयारसोरसरसायनं चान्यहं मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदम्। यथा रसस्पर्शनतो यशोऽपि सुवर्णराश्यात् कमले तथापि कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम्। देहीति नास्तीति वचः प्रवेशात् भीतो रमे त्वां शरणं प्रपद्ये ततस्तदास्मिन् अभयप्रदा त्वं सहैव पत्या मम सन्निधेहि। कल्पद्रुमेण मणिना सहिता सुरम्या निरीक्षे कलामयि रसेन रसायनेन आस्तामतो मम च दृक्करपाणिपाद कृत्या सुवर्ण उपशस्थिरजङ्गमास्युः। आद्यादिविष्णो स्थिरधर्मपत्नी त्वमम्ब पत्या मम सन्निधेहि। आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात्। आद्यादिलक्ष्मी हृदयं पथेभ्यः स्वराज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि भवेद्धनाद्यः तदन्वये श्रीस्थिरतां प्रयाति। यस्य स्मरणमात्रेण सुस्था स्यात् विष्णुवल्लभा तस्याभीष्टं ददात्या सुतं पालयति पुत्रवत्। इदं रहस्यं हृदयं सर्वकामफलप्रदं जपः पञ्चसहस्रं तु पुरश्चरणं उच्यते। ॐ श्रीं श्रियै नमः। त्रिकालं एककालं वा नरो भक्तिसमन्वितः यत्पठेत् पुण्यात् वापि जयाति परमां श्रियं। महालक्ष्मीं समुद्दिश्य निधि भार्गववासरे इदं श्रीहृदयं जप्त्वा पञ्चवारं धनी भवेत्। अनेन हृदयेनान्नं गर्भिण्याभिमन्त्रितं कदापि तत्कुले पुत्रो जायते श्रीपतिस्वयं। नरेणाप्यथवा नार्या लक्ष्मीहृदयमन्त्रिते जले कूचे च कथ्यन्ते मन्दभाग्यो न जायते। यदा आह्वयीनासि च शुक्लपक्षे क्रमोत्सवे संहिते च भक्त्या तथैकोत्तरवारवृद्धया लभेत सवर्णमयी सुवृत्तिः। एकभक्त्यान्वहमेकवर्षं विशुद्धति सप्ततिवारजापि समन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्ष सदाधिकश्रीः। श्रीसाङ्घ्रिभक्तिं हरिदासदास्तिं प्रसन्नमन्त्रार्थहृदयकनिष्ठां गुरोस्मृतिं निर्मलबोधबुद्धिं त्रिदेहि मातः परमं पदं श्रीः। लक्ष्मीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे लक्ष्मि पुनः पुनस्त्वं वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनाशुभोगं आत्रादिलब्धिं सकलार्धसिद्धिं प्रदेहि मे भार्गवि जन्म जन्मनि। सुवर्णवृद्धिं कुरु मे गृहे श्रीः सुधान्यवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः। जायेल्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासां विद्युद्वर्णां बलवरधरां भूषणाज्यां सुशोभां बीजापूरं सरसयुगं बिभ्रतीं स्वर्णपात्रं भद्रायुक्तां मुरभयदामह्यमप्यच्युतश्रीः। इति श्रीलक्ष्मीहृदयम्। अथ पुनः श्रीनारायणहृदयम्। विद्यदारिद्र्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याने लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं प्रतिबलिकमटं तत्र चानन्तभोगि तन्मध्ये भूमिपद्माङ्कुशशिखरदलं कर्णिकाभूतमेरं तत्रत्यं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः। नारायणः परो धाता नारायण नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो देवो विद्यो नारायणः परः। विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते। नारायणाविधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो नमः। वह्निर्नारायणः साक्षान् नारायण नमोऽस्तुते। नारायण उपास्य स्याद् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। हरिर्नारायणः सिद्धिर्नारायण नमोऽस्तुते। निगमावेदितानन्तकल्याणगुणवारिधि नारायण नमस्तेऽस्तु नरकार्णवतारक। जन्ममृत्युजराव्याधिपारसंख्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तुते। वेदशास्त्रार्थविज्ञानसाध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तुते। कालिदासेशलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकशायिने। निरस्त सर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु स्वामिनाहि गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। नारायणस्त्वमेवासि जहराख्ये हृदि स्थितः। प्रेरितः प्रेर्यमाणानां त्वया प्रेरितमानसः। तदाज्ञां शिरसा कृत्वा भजामि जनपावनं। नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वं मायामोहितं विश्वं त्वयैव परिकल्पितं। तदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यत्रातास्ति त्वदन्यं न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्सो भावनात्मकः। तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां समग्रणीः। दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता। आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृक्। त्वदन्यकोत्र पापेभ्यः त्रादास्ति जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव। त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं। यः पठेत् पुण्यां नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। ॐ नमो नारायणाय। इति अथर्वरहस्ये उत्तरभागे आद्यादि श्री महालक्ष्मी नारायणहृदयस्तोत्रं समाप्तम्। श्री हेमाब्जनायिका समेत श्री देवनाथ स्वामिने नमः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। मन्त्रहीनं क्रियाहीनं भक्तिहीनं नारायण यत्स्तोत्रं तु मया देव परिपूर्णं तपस्थिति। प्रायश्चित्तानि अशेषाणि तपः कर्मात्मकानि वै यानि तेषामशेषेण नारायणानुस्मरणं परम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।